शाकंभरी नवरात्र प्रारंभ निमित्ताने अवश्य श्रवण करा। देवी स्तुती। नमस्ते पुंडरीकाक्षीं देवीं परमदेवतां कालीं त्रिनेत्रां वरदां शाम्भवी शाङ्करी शिवां भक्तिप्रियां भक्तिरूपां भवानीं भववल्लभां भैरवीं भीमवदनां भीमां भीमाननां शुभां वैष्णवीं विष्णुरूपां च विष्णुकार्यकरीं क्रियां संहारकारिणीं सृष्टिकारिणीं स्थितिकारिणीं कपर्दिनी करालाक्षीं चन्द्रशोभितमस्तकां श्यामां श्वेतां तथा गौरीं विचित्रां चित्रसुन्दरीं कौमारीं शक्तिदात्रीं च देवानां शक्तिरूपिणीं चतुर्भुजां च द्विभुजां षड्भुजाष्टभुजां तथा देवीं दशभुजां कालीं बहुषोडशसंयुतां अष्टादशभुजां कालस्वरूपां लक्षनेत्रिणीं सहस्रचरणां कोटिछविं निष्फलरूपिणीं स्थूलां शुद्धां च सूक्ष्मां च खर्वां चातमहत्तमां दीर्घजिह्वामप्रमेयां स्तवनीयां बृहच्छिलां कामरूपां कामगमां मन्त्ररूपां जगन्मयीं ब्रह्माण्डकोटिजठरां सर्वामाकाशवासिनीं विन्ध्याद्रिनिलयां शैलतनयां लोकपावनीं शिववृक्षस्थितां बिल्वलस्थां गिरिवासिनीं श्रीदुर्गां दुर्गतिहरां शान्ता शान्तजनप्रियां पद्मालयां च पद्माक्षीं सहस्रदलवासिनीं त्वं स्वाहा त्वं स्वदा त्वं ह्रीस्त्वं बुद्धिस्त्रिविधप्रसुः।